ईशानाम् जगतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसी। तद्वक्षस्थल नित्यवासरसिकाम् तत्क्षान्ति संवर्धिनीम्। पद्मालङ्कृत पाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम्। वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम्। ईशानाम् जगतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसी। तद्वक्षस्थल नित्यवासरसिकाम् तत्क्षान्ति संवर्धिनीम्। पद्मालङ्कृत पाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम्। वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तनत वत्सल सर्वशेषिन्। स्वामिन् सुशील सुलभाश्रित पारिजात श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तनत वत्सल सर्वशेषिन्। स्वामिन् सुशील सुलभाश्रित पारिजात श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। ShareChat. ShareChat.